रूपेण गुरुशिष्ययोः संवादात्मकरूपेण काचित् उपासना उक्ता। तदनन्तरं जाबाल उपकोसलयोः गुरुशिष्ययोः संवादरूपेण च इयम् उपासना अत्र प्रतिपादिता वर्तते। उपकोसलः जाबालस्य शिष्यतां गत्वा 12 वर्षाणि तस्य गुरुकुले उषित्वा विद्याध्ययनं चकार। एवम् अग्निपरिचर्याञ्च श्रद्धया चकार। एकस्मिन् दिने सः खिन्नो जातः उपकोसलः, यतोहि तदनन्तरम् आगताः ये तत्र अन्तेवासिनः ते सर्वेपि विद्याध्ययनं परिसमाप्य समावर्तनाय गुरुभिः तत्र आज्ञप्ताः प्रतिनिवृत्ताश्च। परन्तु उपकोसलः नैव गन्तुं शशाक। मदपेक्षया अनन्तरम् आगताः अन्तेवासिनः गताः, मम तु समावर्तनाय तावत् अनुमतिर्न दत्ता गुरुभिः इत्यत्यन्तं खिन्नः सः आसीत्। तदा आचार्याणि गुरोस्सकाशे पतिसकाशे एवम् उक्तवती, अयं श्रद्धया गुरुशुश्रूषाम् अग्निपरिचर्याञ्च करोति, समावर्तनाय अनुज्ञां देहि इति। अथापि किमपि अनुक्त्वा सः प्रतस्थे अन्यत्र। तदा अत्यन्तं खिन्नः किमपि भोजनादिकं न चकार। तदानीम् आचार्याणि पृष्टवती, किमर्थं नैव भोजनं करोषि इत्यादि। तदा सः कथयति, मानसेन व्याधिना पीडितोऽस्मि। किं तत्र कारणमित्युक्तौ सः एवमुवाच, मदपेक्षया तत्र ये अन्तेवासिनः अन्ये समागतास्ते सर्वे समावर्तनाय आज्ञप्ताः, मम तु तादृशी स्थितिर्नास्ति इति बाधते मे मनः इति। तदानीं तत्र गुरुशुश्रूषारतेन तेन श्रद्धया अग्निपरिचर्या या कृता, आहवनीय गार्हपत्य दक्षिणाग्निरूप त्रेताग्निपरिचर्या या कृता, तादृश तत् श्रद्धया कृत सेवया तुष्टाः अग्नयः तस्मै ब्रह्मविद्यां तत्र प्रयच्छन्ति, एवम् अग्निविद्याञ्च प्रयच्छन्ति इति हि वस्तुस्थितिः। एवं संगतिरस्ति। तस्मिन् सन्दर्भे 14 खण्डपर्यन्तम् एतावान् विचारः उक्तः। प्रायशः सर्वे जानन्ति एव, केवलं मया अनुरणनमेव कृतं। तदनन्तरम् अग्निपरिचर्या द्वारा ये अग्नयः तुष्टाः ते अग्नयः प्रथमतः प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इत्येवम् अवादिषुः। अर्थात् ब्रह्मतत्त्वम् उक्त्वा प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म किं जानीषे इत्युक्ते सति सः निरुत्तरो बभूव, प्राणम् अहं जानामि तत्त्वं, कं ब्रह्म खं ब्रह्म इति तु न जानामि। एतादृश ब्रह्मविद्यया सह अग्निविद्यापि अग्निभिः उक्ता। तद्विषयः इदानीं मया नैव विव्रियते प्रकृतसन्दर्भस्य असम्बद्धत्वात्। अतः अग्निविद्या उपदेशात् परं या ब्रह्मविद्या उक्ता, प्राणो ब्रह्म कं ब्रह्म खं ब्रह्म इति, प्राणं तत्त्वम् अहं जानामि, कं खं तु न जानामि, कं खं ब्रह्म इति तु कथम् इति न जानामि इत्येवम् उक्तवान्। तदनन्तरं तस्य विवरणं, यदेव कं तदेव खं, यदेव खं तदेव कं, कं शब्दः सुखवाची, खशब्दः आकाशवाची,
केवलं कम् इत्युक्तौ केवलं सुखं ब्रह्म इत्युक्तौ तन्न भवति। तस्य व्यावर्तकविशेषणं खं विशिष्टं कम् अर्थात् आकाशविशिष्टं सुखं सुखविशिष्टम् आकाशं। कुतः इत्युक्तौ परस्परव्यावर्तकविशेषणरूपेण तदभिधीयते। केवलं सुखं तद्ब्रह्म न भवति। खं विशिष्टं कम् इत्युक्तौ खं नाम आकाशम्, आकाशविशिष्टं सुखम् एव ब्रह्म। तेन भूताकाशस्य व्यावृत्तिः तादृश लौकिकसुखस्य व्यावृत्तिः खं विशिष्टं कम् कं विशिष्टं खम् इत्युक्तौ सुखविशिष्टम् आकाशम् इत्युक्तौ भूताकाशव्यावृत्त्या आकाशशब्दवाच्यं ब्रह्म इति तु पूर्वम् आकाशस्थल्लिङ्गादित्यस्मिन् अधिकरणे आकाशशब्दवाच्यं ब्रह्म इति निर्णीतं। तत् सुखविशिष्टं ब्रह्म इत्येवं रूपेण तैः उक्तम्। अनन्तरं सः अत्यन्तं तुष्टो जातः। तस्य तुष्टिः मुखे प्रतिबिम्बिता। यदा आचार्यः प्रतिनिवृत्तः सः तस्य मुखं दृष्ट्वा एव अत्यन्तं तुष्टोऽसि किं ब्रह्मविद्याधिगता इत्येवं सः पप्रच्छ। अयं तावत् भीत्या गुरुणा यदि नोच्यते कथमहं जानीयाम्, अतः गुरुणा एव तद्वक्तव्यं, भवन्तः एव कथयन्तु ब्रह्मविद्याम् इति अग्निभिः या विद्या उक्ता तत् गूहयित्वा सः अर्धमेव अङ्गीचकार, किञ्चिदेव उक्तम् इति। तदनन्तरं गुरुः तस्मै यदिष्टं तव तद्ब्रह्मविद्याम् अहं ब्रवीमि इत्यारभते। एवं सङ्गतिः। सम्यक् जातं किल एतावत्पर्यन्तम्? अनुपपत्तिः अस्ति चेत् सन्देहः मया कदाचित् विस्मृतः परित्यक्तः अपि स्यात्। य एषोक्षिणि पुरुषो दृश्यते एष आत्मेति होवाच एतदमृतम् अभयम् एतद्ब्रह्मेति तद्यद्यपि अस्मिन् सर्पिर्वा उदकं वा सिञ्चति वर्त्मनि एव गच्छति। इदानीं कं ब्रह्म खं ब्रह्म इति यद् ब्रह्मतत्त्वमुक्तं तस्यैव विवरणम् इदानीं ब्रह्मतत्त्वस्यैव विवरणं। य एषो अक्षिणिपुरुषो दृश्यते निवृत्तचक्षुर्भिः ब्रह्मचर्यादि साधनसम्पन्नैः शान्तैः विवेकिभिः दृष्टेर्द्रष्टा चक्षुषश्चक्षुः इत्यादि श्रुत्यन्तरात्। य एषो अक्षिणिपुरुषो दृश्यते। अक्षिस्थानापन्नः पुरुषः। अक्षि स्थानम् अभिधीयते। सर्वव्यापिनः पुरुषस्य किञ्चित् स्थाननिर्देशः इत्युक्तौ उपासनार्थमेव। सर्वव्यापकस्य तावत् एकत्र स्थाननिर्देशः उपासनार्थं परित्यज्य अन्यो अर्थः अथवा तस्य सार्थक्यञ्च वक्तुं न शक्यते। अतः य एषो अक्षिणिपुरुषो दृश्यते, यः पुरुषः परमात्मा दृश्यते, कैर्दृश्यते इत्युक्तौ सर्वैरपि न दृश्यते। कोऽभिप्रायः अत्र अक्षिणिपुरुषदर्शनम् इति अत्र उच्यते खलु? कीदृशः पुरुषः दृश्यते अक्षिणि? किं स्वरूपं तद्? सत्यं तत्रैव चक्षुः दृश्यते। चक्षुषि पुरुषः दृश्यते इति अत्र स्पष्टम्। एषः अक्षिणिपुरुषः इति उच्यते। तत् नैव नैव छायात्मा न भवति। अत्र विषयः कः इत्युक्तौ य एषोक्षिणिपुरुषो दृश्यते इति यद्यपि मन्त्रे अस्ति, परन्तु तस्यैव परिपूर्णार्थं भाष्यकारैः विवरणम् एवं दत्तम्। उत्तरत्र पुरुषः दृश्यते कैः? सर्वैरपि न दृश्यते। सर्वे द्रष्टुं न प्रभवन्ति। सर्वे किं प्रभवन्ति द्रष्टुं? छायात्मानं कदाचित् द्रष्टुं प्रभवन्ति। अतः छायात्मानं पश्यन्ति वा इत्युक्तौ छायात्मपक्षः अत्र न स्वीक्रियते। अतः तत्र भाष्यकारैर्विशेषणं दत्तं निवृत्तचक्षुर्भिः ब्रह्मचर्यादिसाधनसम्पन्नैः शान्तैः विवेकिभिः इति 4 विशेषणानि दत्तानि। तैरेव दृश्यते, न तु अन्यैः। अन्तरोपपत्तेः इति अन्तरधिकरणोक्तरीत्या लौकिकत्व शास्त्रीयत्वाभ्यां संशयः एवं। लौकिकदर्शनमिति पूर्वपक्षः। लौकिकदर्शनं छायात्मपक्षः। श्रुतिप्रसिद्धिः
न चर्मचक्षुर्भिः इति अत एव उच्यते निवृत्तचक्षुर्भिः इति विशेषणं दत्तं। निवृत्तचक्षुर्भिः इति चक्षुशब्दः सर्वेन्द्रिय उपलक्षकः। निवृत्तचक्षुर्भिः आवृत्तचक्षुर्भिः इति तेजोमयः इति न अर्थः। केवलं तत्र पुरुषः इत्युक्तौ परमात्मा इत्येव। परमात्मनः तत्र उपासनार्थं स्थानं कल्प्यते चक्षुस्थानं। चक्षुषि विद्यमानः परमात्मा इति सर्वव्यापकस्य एतत् स्थानापन्नत्वेन उपासनं यदि क्रियते, यथा वाचं धेनुमुपासीत इत्यादि उपासनास्थले वाचः एव धेनुत्वेन उपासनम्, एवं परमात्मनः अत्र प्रतीकरूपेण उपासनं न भवति, स्थानापन्नत्वेनैव उपासनम् इत्येवम् तथा न सः विषयः अन्यः। दिव्यं ददामि ते चक्षुः इत्यत्र चक्षुस्तावत् साधनं तत्र। अत्र चक्षुस्थानापन्नः उपास्यत्वेन अभिधीयते, चक्षुर्नाभिधीयते। तत्र सविशेषब्रह्मणनिर्देशः एवं तत्र सविशेषं ब्रह्म इति न भवति। सविशेषं ब्रह्म उपास्यं ब्रह्म सगुणं ब्रह्म अभिधीयते। एवं अक्षिस्थाने उपलक्षितः परमात्मा अत्र उपास्यत्वेन अभिधीयते। एवं पुरुषः इति आकारः न तत्र अत्र उक्तानि विशेषणानि निर्विशेषब्रह्म एवम् अत एव चत्वारि तत्तु अग्रे स्पष्टं भवति न तदा एतादृशैः साधनैः विशिष्टः चक्षुषि कीदृशं स्वरूपं स पश्यति तत्र इति दृश्यते इति अस्ति। दृश्यधातोः तदा किं वक्तव्यं? सगुणरूपमेव वक्तव्यं। यद्यपि निर्गुणब्रह्मणः अत्र प्रकरणमिदानीं किन्तु उपासनम् इदानीम् उच्यते। अतः इदं निर्गुणोपासनम् इति कथयितुं न शक्यते, यतोहि स्थानमुक्तं चक्षुस्थानम्। अतः अपेक्षितं तदेव कीदृशं चक्षु तथा न माण्डूक्योपनिषदि अपि दक्षिणाक्षिमुखे विश्वः, तर्हि अत्रापि दक्षिणाक्षरे उच्यते किल, अक्षिणी नाम दक्षिणाक्षिणी इत्येव किल। एवं अत्र तथा पदं नास्ति, किन्तु प्रायवादात् एवं वक्तव्यं। प्रायवादानुसारेण एवं वक्तव्यं। प्रायशः सर्वत्रापि दक्षिणाक्षिणी परमात्मा इत्येव व्यवहारः अस्ति वेदान्ते। माण्डूक्योपनिषदि तु सविशेषब्रह्मणः प्रसक्तिर्नास्ति, तर्हि तदनुसारं पश्यामश्चेदिदमपि निर्गुणं ब्रह्म इत्येव वक्तव्यं भवति। न अत्र अनुवादः कथं क्रियते इत्युक्तौ तत्र उत्तरत्र यानि चत्वारि विशेषणानि दत्तानि निवृत्तचक्षुर्भिः ब्रह्मचर्यादिसाधनसम्पन्नैः शान्तैः विवेकिभिः सह दृश्यते इत्युक्तौ सत्यं तैः दृश्यते। इदानीम् उपासकैः कथम् उपास्यं तद्ब्रह्म इत्युक्तौ अक्षिस्थानापन्नत्वेनैव तद्विशिष्टरूपेणैव उपासनं यदा क्रियते, विवेकिभिः अक्षिस्थानापन्नत्वमात्रेण अक्षि अपि तस्य सम्बद्धम् इति तैः नैव ज्ञायते। ते तावत् अक्षिस्थानसम्बन्धं विनैव स्वरूपं जानन्ति, परन्तु अन्ये तावत् एवं ज्ञातुं न प्रभवन्ति, परन्तु तादृशरूपेण उपासितुं प्रभवन्ति तत्स्थानापन्नत्वेन परमात्मानं। तदेव उत्तरत्र अभिधीयते। चक्षुषश्चक्षुः इति बृहदारण्यकश्रुतिरपि उदाहरणम् एवं वाचोः वाचं चक्षुषश्चक्षुरतिमुच्यधीराः। एवं दृश्यते इति क्रियापदेन दृश्यते अभियामुद्या इति ब्रह्मणेव तादृश एवं प्रयुज्यते। एवम् आत्मा वा अरे द्रष्टव्यः इत्येव
अतएव निवृत्तचक्षुर्भिः निवृत्तानि चक्षुर्भिः इत्युक्तौ चक्षुरादिकरणैः इन्द्रियैः येषान्ते निवृत्तचक्षुषः तैः निवृत्तचक्षुर्भिः। तदनन्तरं ब्रह्मचर्यादिसाधनसम्पन्नैः इत्युक्तौ सर्वेषाम् इन्द्रियाणां स्वायत्तीकरणं यैः कृतं जितेन्द्रियत्वं तादृशजितेन्द्रियैः। अनन्तरं बाह्यकरणानि सर्वाण्यपि यद्यपि वशीकृतानि अन्तरिन्द्रियं यदि नैव वशीकृतं तैः द्रष्टुं न शक्यते। अतः शान्तैरपि अतः शान्तैः। तदनन्तरं केवलं निवृत्तचक्षुष्त्वं विवेकिभिः इत्यनेन एतत् साधनेन फलं किं साध्यं तादृशसाध्यवद्भिः साध्यमपि तैः सम्पादितमस्ति। एतादृशविशेषणविशिष्टैः साधकैः यद् ब्रह्मज्ञानं सम्पादितं तैः यः अक्षिणिपुरुषो दृश्यते सः अक्षिस्थपुरुषः अन्यैः उपास्यत्वेन अभिधीयते। दृश्यते इत्यस्य साक्षात् क्रियते इत्येव अर्थः। एवं दृश्यते इत्यस्य तावत् तथा कथनेन परमात्मनः तत्र दृश्यत्वम् इति न साक्षात् क्रियते इत्येव। दृश्यत्वम् इत्युच्यते चेत् पुनः अनर्थः। दृश्यत्वे इत्युक्तौ विषयत्वम् आगच्छति परमात्मनः विषयित्वं तु गच्छति। दृश्यते इति कथने द्रष्टा भिन्नः इति स्यात् एवं तावदेव। अतः अग्रे एवं वेद इत्यस्ति तत्र तु उपासनमित्येव वक्तव्यं। य एवं वेद उपास्ते उपासनविधानं तु अत्र अस्मिन् वाक्ये नास्ति। एवं इदं तु सर्वं निर्गुणस्यैव स्वरूपम् अभिधत्ते। य एषोक्षिणे पुरुषो दृश्यते एष आत्मेति होवाच एतदमृतम् अभयम् एतद् ब्रह्मेति तद्यद्यप्यस्मिन् सर्पिर्वोदकं वा सिञ्चति वर्त्मनि एव गच्छति। आवृत्तचक्षुः तत्तु सत्यं तत्र निवृत्त बाह्यसाधनानि यस्य सः आवृत्तचक्षुः। परन्तु चक्षुषश्चक्षुः इति श्रुत्युदाहरणं दत्तं। तेन किं भवति वयं सर्वेपि किं जानीमः चक्षुर्द्रष्टृरूपेण वयं जानीमः। परन्तु चक्षुः न द्रष्टृ दर्शनसाधनं भवति चक्षुः। द्रष्टा तद्भिन्नः द्रष्टा तावत् क्षेत्रज्ञः सः जीवः। एवं चक्षुषः अपि चक्षुः इति कथनेन दर्शनसाधनस्य साधनात् पृथग्भूतः। यदि दर्शनसाधनैः विशिष्टः द्रष्टा कश्चित् भवति इत्युच्यते द्रष्टा कः द्रष्टुरपि द्रष्टा सः भवति। द्रष्टुरपि द्रष्टा सः भवति यस्य द्रष्टा अन्यः नास्ति। एवं किल तत्तद् विषयविशेषदर्शनायैव चक्षुरादिसाधनम्। एवं गन्धाय घ्राणम् इत्यादि। एवं चक्षुषश्चक्षुः इत्यादि श्रुत्यन्तरात्। ननु अग्निभिः उक्तं वितथं यतः आचार्यस्तु ते गतिं वक्ता इति गतिमात्रस्य वक्ता इत्यवोचन् भविष्यद्विषय अपरिज्ञानञ्च अग्नीनां। पुनः तदुपरि शङ्कते अग्निभिरुक्तं वितथम्। अग्निभिः यदुक्तम् अग्निभिः पूर्वम् अग्निविद्या उक्ता तदनन्तरं ब्रह्मविद्यापि उक्ता। प्राणो ब्रह्म कं ब्रह्मेति। तर्हि ब्रह्मविद्या तैः उक्ता किल। तदनन्तरम् आचार्यस्तु ते गतिं वक्ता। एतादृश उपासनायाः फलं
गत्या सम्पाद्यते तादृशगतिः कीदृशी इति तु भवदाचार्यः एव उपदिशति इत्येवम् अग्नयः अवोचन्। परन्तु इदानीम् आचार्यः गतिं न कथयति, पुनः ब्रह्मस्वरूपमेव कथयति किल, तर्हि अग्निवचनं तत्र मृषावादित्वम् अग्नेः सञ्जातम्, अग्निभिरुक्तं विततं। यतः आचार्यस्तु ते गतिं वक्ता इति गतिमात्रस्य वक्ता इति कथना, गतिं परित्यज्य इदानीम् एष अक्षिणिपुरुषो दृश्यते पुनः ब्रह्मस्वरूपमेव कथयति, तर्हि अग्नेः मृषावादित्वम् आगतम् इति। भविष्यद्विषय अपरिज्ञानञ्च अग्नीनां, किञ्च भाविकाले किं भविष्यति इति अग्नयः नैव जानन्ति, अपरिज्ञानं तेषाम् अग्नीनाम् इति। तस्य सिद्धान्ती कथयति नैष दोषः, अग्नीनां भविष्यद्विषय अपरिज्ञानमपि न भवति, अग्निवचनमपि असत्यं वितथमपि न सम्भवति। कुतः? सुखाकाशस्यैव अक्षिणि दृश्यते इति द्रष्टुरनुवादात्। यः द्रष्टा अत्र एषो अक्षिणिपुरुषो दृश्यते इत्यत्र द्रष्टृत्वेन योऽयं पुरुषः उक्तः, सः तत्र अग्निभिः यः पुरुषः उक्तः, यः परमात्मा उक्तः, तस्यैव अनुवादः। अनुवादत्वम् इत्युक्तौ पूर्वं तावत् उक्तस्यैव किल अनुवदति, अतः पूर्वम् उक्तमेव अर्थम् अनुवदति इति उक्तत्वा पूर्वं किम् उक्तं? सुखाकाशस्य ब्रह्मस्वरूपत्वम् उक्तं। सुखाकाशस्य ब्रह्मस्वरूपत्वात् तादृशसुखाकाशमेव अत्र अक्षिणि दृश्यते, सुखाकाशरूपं ब्रह्मैव अक्षिणि दृश्यते इति द्रष्टुरेव अनुवादः कृतः। अतः अग्नेः वचनं मिथ्या न भवति। एष तत्र पूर्वं कानिचित् विशेषणानि उक्तानि, इदानीम् अन्यानि कानिचित् विशेषणानि उच्यन्ते। न एतेषां गतिशब्देन ज्ञानार्थकत्वे गतिशब्दः अत्र स्वीकार्यो वा न? गतिशब्दः गमनार्थेव अस्ति, तावत्पर्यन्तम् अपेक्षा नास्ति इति भात्यते। ये गत्यर्थः इति तावत्पर्यन्तम् अपेक्षा नास्ति इति श्रुतोपनिषत्कगत्यभिधानाच्चेति न। अत्र कं खम् इत्येवम् उक्तं किल, काखशब्दाभ्यां किञ्चित् विशिष्टमेव उपदिश्यते। कं विशिष्टं खं, खं विशिष्टं कं, यद्यपि तत्तु निर्गुणमेव, अथापि विशिष्टरूपेण किमर्थमुच्यते इत्युक्तौ उपासना एव। विशिष्टरूपेण कथनं सर्वत्र उपासना एव, नो चेत् सर्वत्र शुद्धरूपेणैव वक्तुं शक्येत। सत्यं ज्ञानमनन्तं ब्रह्म इत्यस्मिन्नपि वाक्ये शुद्धमेव स्वरूपम् अभिधीयते, सत्यत्वज्ञानत्व अनन्तत्वविशिष्टम् इति न। तत्र यद्यपि सत्यज्ञानानन्तशब्दाः अभिधीयन्ते, सत्यत्वविशिष्टं ब्रह्म इति नार्थः। अतद्व्यावृत्तिमुखेन तत्र शुद्धस्यैव परमात्मनः प्रतिपादनात्। एवमेव अत्र यदेव कं तदेव खं, यदेव खं तदेव खम् इति कं विशिष्टं खं, खं विशिष्टं कम् इत्युक्तौ विशिष्टरूपेण कथनं तु उपास्य। अतः उपास्यत्वं तत्र परमात्मनः यदुक्तं तस्य गतिः आचार्येण अभिधीयते इति उक्तमासीत्। तदेव निर्देशे आनन्दस्यैव विशिष्टरूपेण वर्णनं।